रूपे महारावे सर्वशत्रुभयङ्करी भक्तिभ्यो वरदे देवी दे त्राहि मां शरणागतम् ॐ सुरासुरार्चिते देवि दे दे सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि दे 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 मां शरणागतम् जटाचूटसमायुक्ते लोलाजिह्वान्तकारिणी द्रुतबुद्धिकरे त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हरमे देवी त्राहि मां शरणागतम् वं ह्रूं ह्रूं कामये देवि बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहिमां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरे त्राहि मां शरणागतम् इन्द्रादेवीलसत्वं वन्वन्दिते त्राहि मां शरणागतम् अष्टभ्यां च च चतुर्दश्यां नवम्यां यः पढेन्नरः षण्मासः सिद्धिमाप्नोति नात्र कार्या विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडायां वापि सङ्ग्रामे जाड्ये दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्यस्तुत्वा च योनिमुद्रां प्रदर्शयेत् इति नीलसरस्वतीस्तोत्रम्